सिरिपितृस्तोत्रम् रुचिरोवाच अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मानवादीनां च नेतारः सूर्याचन्द्रमनुस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च व्यायव्यग्योर्नभस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनीन्द्रस्य सर्वलोकनमस्कृतान् अक्षयस्य सदा ध्रातन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयस्य सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाराधान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोममयं विश्वं यत् एतदशेषतः ये च तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधाभुजः अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मानवादीनां च नेतारः सूर्याचन्द्रमनुस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च व्यायव्यग्योर्नभस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनीन्द्रस्य सर्वलोकनमस्कृतान् अक्षयस्य सदा ध्रातन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयस्य सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाराधान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोममयं विश्वं यत् एतदशेषतः ये च तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधाभुजः अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मानवादीनां च नेतारः सूर्याचन्द्रमनुस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च व्यायव्यग्योर्नभस्तथा द्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनीन्द्रस्य सर्वलोकनमस्कृतान् अक्षयस्य सदा ध्रातन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयस्य सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाराधान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम्
अग्रिरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्रिशोममयं विश्वं यत् एतदशेषतः ये च तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधाभुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मानवादीनां च नेतारः सूर्याचन्द्रमनुस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च व्यायव्यग्योर्नभस्तथा ध्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनीन्द्रस्य सर्वलोकनमस्कृतान् अक्षयस्य सदाध्रातन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयस्य सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाराधान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्रिरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्रिशोममयं विश्वं यत् एतदशेषतः ये च तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधाभुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मानवादीनां च नेतारः सूर्याचन्द्रमनुस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च व्यायव्यग्योर्नभस्तथा ध्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनीन्द्रस्य सर्वलोकनमस्कृतान् अक्षयस्य सदाध्रातन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयस्य सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाराधान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्रिरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्रिशोममयं विश्वं यत् एतदशेषतः ये च तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधाभुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तऋषीणां तथान्येषां तान् नमस्यामि कामदान् मानवादीनां च नेतारः सूर्याचन्द्रमनुस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च व्यायव्यग्योर्नभस्तथा ध्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनीन्द्रस्य सर्वलोकनमस्कृतान् अक्षयस्य सदाध्रातन् नमस्येऽहं कृताञ्जलिः
प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयस्य सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाराधान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोममयं विश्वं यत् एतदशेषतः ये च तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः। अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मानवादीनां च नेतारः सूर्याचन्द्रमनुस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च व्यायव्यग्योर्नभस्तथा ध्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनीन्द्रस्य सर्वलोक नमस्कृतान् अक्षयस्य सदाध्रातन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयस्य सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाराधान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोममयं विश्वं यत् एतदशेषतः ये च तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः। अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मानवादीनां च नेतारः सूर्याचन्द्रमनुस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च व्यायव्यग्योर्नभस्तथा ध्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनीन्द्रस्य सर्वलोक नमस्कृतान् अक्षयस्य सदाध्रातन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयस्य सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाराधान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोममयं विश्वं यत् एतदशेषतः ये च तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः। अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मानवादीनां च नेतारः सूर्याचन्द्रमनुस्तथा
तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च व्यायव्यग्योर्नभस्तथा ध्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनीन्द्रस्य सर्वलोक नमस्कृतान् अक्षयस्य सदाध्रातन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयस्य सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाराधान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोममयं विश्वं यत् एतदशेषतः ये च तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधाभुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मानवादीनां च नेतारः सूर्याचन्द्रमनुस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च व्यायव्यग्योर्नभस्तथा ध्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनीन्द्रस्य सर्वलोक नमस्कृतान् अक्षयस्य सदाध्रातन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयस्य सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाराधान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोममयं विश्वं यत् एतदशेषतः ये च तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधाभुजः अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारिचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मानवादीनां च नेतारः सूर्याचन्द्रमनुस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि नक्षत्राणां ग्रहाणां च व्यायव्यग्योर्नभस्तथा ध्यावा पृथिव्योश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनीन्द्रस्य सर्वलोक नमस्कृतान् अक्षयस्य सदाध्रातन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरे भयस्य सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभयस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाराधान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोममयं विश्वं यत् एतदशेषतः ये च तेजसि ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणिश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यतमानसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधाभुजः
इति श्रीपितृस्तोत्रम् श्रीपित्रार्पणमस्तु। ॐ पितृदेवाय ॐ श्रीपितृभ्यो नमः।